महालक्ष्मी स्तुति इंद्रकृत धन धान्य वृद्धि हेतु व्यापारिक क्षेत्र उन्नति हेतु अतिशीघ्र महालक्ष्मी कृपा प्राप्ति हेतु श्रवण। इंद्र उवाच ओं नमः कमलवासिन्ये नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रवीक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णसौभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः शय्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मी लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मी इन्द्रगेहे राजलक्ष्मीन् पालये गृहलक्ष्मी च गृहीणां गृहे च गृहदेवता सुरभिः सा गावां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मता त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा च शुभानना पारमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकं जीवनमतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाषो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनः स्वया युक्तो स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता सनधानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनः सनात्यक्तः स चेज्जीवति देवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितां सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् प्रयाहीना बन्धुहीनाश भिक्षुकाः सर्वसम्पद्विहीनाश तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि यशो मह्यं च देहि वे कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितां प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वर्यमेव च फलश्रुतिः इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेद्राज राजेश्वरो महान् सिद्धे स्तोत्रं यदि पठेत् सोऽपि कल्पतरोन्नरः
पञ्चलक्षजपेनेव स्तोत्रसिद्धिर्भवेन्नरां सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी तदाजेन्द्रो भविष्यति न संशयः इति श्रीब्रह्मवैवर्तमहापुराणे इन्द्रगतलक्ष्मीस्तोत्रं सम्पूर्णम्। इन्द्र उवाच ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णसौभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः शय्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मी लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मी इन्द्रगेहे राजलक्ष्मीन् पालये गृहलक्ष्मी च गृहीरां गृहे च गृहदेवता सुरभिः सा गावां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मता त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा च शुभानना पारमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकम् जीवनमतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाषो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनः स्वया युक्तो स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता सनधानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनः सनात्यक्तः स चेज्जीवति देवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितां सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैविग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् प्रयाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि यशो मह्यं च देहि वे कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितां प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वर्यमेव च फलश्रुतिः इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेद्राज राजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरोन्नरः
पञ्चलक्षजपेनेव स्तोत्रसिद्धिर्भवेन्नरां सिद्धे स्तोत्रं यदि पठेन् मासमेकं च संयतः महासुगीतराजेन्द्रो भविष्यति न संशयः इति श्रीब्रह्मवैवर्तमहापुराणे इन्द्रगतलक्ष्मीस्तोत्रं सम्पूर्णम्। इन्द्र उवाच ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णसौभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः शय्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मी लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मी इन्द्रगेहे राजलक्ष्मीन् पालये गृहलक्ष्मी च गृहीरां गृहे च गृहदेवता सुरभिः सा गावां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मता त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा च शुभानना पारमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकं जीवनमतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाषो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीन स्वया युक्तो स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता सनधानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनः सनात्यक्तः सचेज्जीवति देवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितां सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैविग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् प्रयाहीना बन्धुहीनाश भिक्षुकाः सर्वसम्पद्विहीनाश तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि यशो मह्यं च देहि वे कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितां प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वर्यमेव च फलश्रुतिः इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेद्राज राजेश्वरो महान् सिद्धे स्तोत्रं यदि पठेत् सोऽपि कल्पतरोन्नरः
पञ्चलक्षजपेनेव स्तोत्रसिद्धिर्भवेन्नरां सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुगीतराजेन्द्रो भविष्यति न संशयः इति श्रीब्रह्मवैवर्तमहापुराणे इन्द्रगतलक्ष्मीस्तोत्रं सम्पूर्णम्। इन्द्र उवाच ॐ नमः कमलवासिन्ये नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णसौभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः शय्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मी लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मी इन्द्रगेहे राजलक्ष्मी न पालये गृहलक्ष्मी च गृहीरां गृहे च गृहदेवता सुरभिः सा गावां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मता त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा च शुभानना पारमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकं जीवनमतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाषो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीन स्वया युक्तो स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता सनधानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनः सनात्यक्तः सचेज्जीवति देवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितां सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैविग्रस्त्वं च विषयं देहि मह्यं सनातनी वयं यावत् प्रयाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि यशो मह्यं च देहि वे कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितां प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वर्यमेव च फलश्रुतिः इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेद्राज राजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरोन्नरः
पञ्चलक्षजपेनेव स्तोत्रसिद्धिर्भवेन्नरां सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुगीतराजेन्द्रो भविष्यति न संशयः इति श्रीब्रह्मवैवर्तमहापुराणे इन्द्रगतलक्ष्मीस्तोत्रं सम्पूर्णम्। इन्द्र उवाच ॐ नमः कमलवासिन्ये नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णसौभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः शय्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मी लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मी इन्द्रगेहे राजलक्ष्मीन् पालये गृहलक्ष्मी च गृहीरां गृहे च गृहदेवता सुरभिः सा गावां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मता त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा च शुभानना पारमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकं जीवनमतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाषो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनः स्वया युक्तो स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता सनधानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनः सनात्यक्तः स चेज्जीवति देवतः त्वया हीनो च न कोऽपि न जीवत्येव निश्चितां सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैविग्रस्त्वं च विषयं देहि मह्यं सनातनी वयं यावत् प्रयाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि यशो मह्यं च देहि वे कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितां प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वर्यमेव च फलश्रुतिः इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेद्राज राजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरोन्नरः
पञ्चलक्षजपेनेव स्तोत्रसिद्धिर्भवेन्नरां सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुगीतराजेन्द्रो भविष्यति न संशयः इति श्रीब्रह्मवैवर्तमहापुराणे इन्द्रगतलक्ष्मीस्तोत्रं सम्पूर्णम्। इन्द्र उवाच ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिपदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः शय्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मी लक्ष्मी क्षीरोदसागरे स्वर्गलक्ष्मी इन्द्रगेहे राजलक्ष्मी पालये गृहलक्ष्मी च गृहीरां गृहे च गृहदेवता सुरभिः सा गावां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मता त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा च शुभानना पारमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकं जीवनमतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाषो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनः स्वया युक्तो स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता सनधानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनः सनात्यक्तः स चेज्जीवति देवतः त्वया हीनो जन कोऽपि न जीवत्येव निश्चितां सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैविग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् प्रयाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि यशो मह्यं च देहि वे कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितां प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वर्यमेव च फलश्रुतिः इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेद् राजेश्वरो महान्
सिद्धेशो त्वं यदि पठेत् सोऽपि कल्पतरोन्नरः पञ्चलक्षजपेनेव स्तोत्रसिद्धिर्भवेन्नरां सिद्धेशो त्वं यदि पठेन् मासमेकं च संयतः महासुगीतराजेन्द्रो भविष्यति न संशयः इति श्रीब्रह्मवैवर्तमहापुराणे इन्द्रगतलक्ष्मीस्तोत्रं सम्पूर्णम्। इन्द्र उवाच ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णसौभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः शय्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मी लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मी इन्द्रगेहे राजलक्ष्मी नृपालये गृहलक्ष्मी च गृहीरां गृहे च गृहदेवता सुरभिः सा गावां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मता त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा च शुभानना पारमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकं जीवनमतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाषो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीन स्वया युक्तो स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता सनधानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनः सनात्यक्तः सचेज्जीवति देवतः त्वया हीनो जन कोऽपि न जीवत्येव निश्चितां सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैविग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् प्रयाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि यशो मह्यं च देहि वे कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितां प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वर्यमेव च फलश्रुतिः इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेद्राज राजेश्वरो महान् सिद्धे स्तोत्रं यदि पठेत् सोऽपि कल्पतरोन्नरः
पञ्चलक्षजपेनेव स्तोत्रसिद्धिर्भवेन्नरां सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी तदा चेन्द्रो भविष्यति न संशयः इति श्रीब्रह्मवैवर्तमहापुराणे इन्द्रगतलक्ष्मीस्तोत्रं सम्पूर्णम्। इन्द्र उवाच ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णसौभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः शय्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मी लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मी इन्द्रगेहे राजलक्ष्मीन् पालये गृहलक्ष्मी च गृहीरां गृहे च गृहदेवता सुरभिः सा गावां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मता त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा च शुभानना पारमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकं जीवनमतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाषो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीन स्वया युक्तो स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता सनधानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनः सनात्यक्तः सचेज्जीवति देवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितां सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैविग्रस्त्वं च विषयं देहि मह्यं सनातनी वयं यावत् प्रयाहीना बन्धुहीनाश भिक्षुकाः सर्वसम्पद्विहीनाश तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि यशो मह्यं च देहि वे कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितां प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वर्यमेव च फलश्रुतिः इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेद्राज राजेश्वरो महान् सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरोन्नरः
पञ्चलक्षजपेनेव स्तोत्रसिद्धिर्भवेन्नरां सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी तदा चेन्द्रो भविष्यति न संशयः इति श्रीब्रह्मवैवर्तमहापुराणे इन्द्रगतलक्ष्मीस्तोत्रं सम्पूर्णम्।